जय जगन्नाथ समस्त आज शुभ संध्या। आसतु आज आम रामायण केतोटी प्रश्न विषय आलोचना करवा वस्तुनिष्ठ प्रश्न गुड़िक। ता पूर्व जो मैंने नंदसार क्रिएटिविटी यूट्यूब चैनल को सब्सक्राइब करना सब्सक्राइब कर दिंतु, पाखरे था बेल आइकन को दबाई दिंतु, जहाँफल नुआ नुआ वीडियो सर्वप्रथम पाइपर। आसतु आरंभ करवा। एक नंबर प्रश्न, यह प्रश्न उत्तर अच्छी आम आलोचना करवा। रामनवमी कस्मिन् मासे कस्यां च तिथौ भवति? रामनवमी कस्मिन् मासे कस्यां च तिथौ भवति? उत्तरमस्ति अत्र चैत्रशुक्लनवम्यां। चैत्रशुक्लनवम्यां रामनवमी भवति। इक्ष्वाकुवंशस्य राजगुरु कः? इक्ष्वाकुवंशस्य राजगुरु भवति वसिष्ठः। उर्मिला लक्ष्मणयोः कति पुत्राः? उर्मिला लक्ष्मणयोः कति पुत्राः? द्वौ पुत्राः आसन्। मातुलः लङ्कादीपस्य प्रथमः पालकश्च कः? उत्तर माल्यवान्। रामायणे सञ्जीवनौषधीनां को वैद्यः लक्ष्मणं पुनरुज्जीवितवान्? उत्तरं सुषेणं। सीता लवकुशौ कुत्र प्रसूतवती? सीता लवकुशौ कुत्र प्रसूतवती? वाल्मीकिराश्रमे। वाल्मीकि आश्रम रे। सीतामपहृत्य गच्छता रावणेन सह प्रथमं कः युद्धम् अकरोत्? सीतामपहृता गच्छता रावणेन सह प्रथमं कः युद्धम् अकरोत्? उत्तरं भवति जटायु। वाल्मीकेः पूर्वतनं नाम किम् आसीत्? वाल्मीकेः पूर्वतनं नाम किम् आसीत्? रत्नाकरः। रत्नाकरः आसीत् वाल्मीकेः पूर्वतनं नाम। दशरथस्य पुत्र्याः नाम किम्? दशरथस्य पुत्र्याः नाम शान्ता। दशरथस्य तृतीयायाः पुत्रवध्या नाम किम्? माण्डवी आसीत्। दशरथः कस्यां पत्न्याः पुत्रद्वयं प्राप्तवान्? दशरथः कस्यां पत्न्यां पुत्रद्वयं प्राप्तवान्? कनिष्ठायाम् अथवा सुमित्रा। अशोकवनविध्वंसकः कः? अशोकवनविध्वंसकः कः? हनुमान्। कुम्भनिकुम्भौ कस्य पुत्रौ? कुम्भनिकुम्भौ कस्य पुत्रौ? उत्तरं कुम्भकर्णस्य। कुम्भकर्णस्य पुत्रः। कुम्भ केन हतः? कुम्भ सुग्रीवेण हतः। हतः निकुम्भ हनुमतः हतः। ऋष्यशृङ्गमहर्षि कस्य जामातः? दशरथस्य जामातः। प्रश्न कैकस्या कति पुत्राः? के च ते? उत्तरं त्रयः भवति। रावणः, कुम्भकर्णः, विभीषणः। रावणः एकम्, अन्ये च कुम्भकर्णः, पुनः विभीषणः, त्रयः। प्रश्नः कैकस्याः ज्येष्ठपुत्रवधूः काः? मन्दोदरी ज्येष्ठपुत्रवधूः। रावणस्य नाभिमण्डले अमृतभाण्डः अस्ति इति कः कथयति? रावणस्य नाभिमण्डले अमृतभाण्डः अस्ति इति कः कथयति? विभीषणः कथयति। सीता प्रतिकृत्य राम कं यज्ञं करोति? अश्वमेधयज्ञम्। अश्वमेधयज्ञम्। आदिकवि कः? आदिकवि कः? आदिकवि वाल्मीकिः। कस्य महर्षिपत्न्याः इन्द्रः आसक्तः? गौतमपत्न्याम् अहल्यायाम्। इन्द्रं कः राक्षसपुत्रो जितवान्? मेघनादः। दशरथस्य कुलगुरु कः आसीत्? दशरथस्य कुलगुरु आसीत् वसिष्ठः। रामायणे कति स्कन्धाः सन्ति? रामायणे 7 स्कन्धाः सन्ति। रामायणे कति स्कन्धाः सन्ति? रामायणे 7 स्कन्धाः सन्ति। वाल्मीकि रामायणे कस्य रसस्य प्रधानता वर्तते? करुणरसस्य प्रधानता वर्तते। लौकिक संस्कृत साहित्यस्य आदिकाव्यं किं? वाल्मीकिकृत रामायणं। वाल्मीकिकृत रामायणे कति श्लोकाः सन्ति? वाल्मीकिकृत रामायणे 24,000 श्लोकाः सन्ति, अर्थात् 24,000 श्लोकाः सन्ति। रामायणस्य रचनाकालः को अस्ति? रामायणस्य रचनाकालः 500 ईश पूर्वं भवति। श्रीराम कस्य महर्षे
यज्ञम् अरक्षत् विश्वामित्रमहर्षेः। वानरसेना कस्मिन् अवतारे विष्णु आसीत्? श्रीराम अवतारे। कुञ्जरस्य पुत्री केसरी नाम्नः पत्नी हनुमतः माता च का? हनुमतः माता अंजना। अयोनिया इति कस्या प्रातः स्मरणीया विशेषणं? सीतायाः। शची इन्द्रयोः पुत्रस्य नाम किं? जयन्तः। शची इन्द्रयोः पुत्रस्य नाम जयन्त। अरुन्धती कस्य ऋषेः पत्नी? वसिष्ठस्य पत्नी भवति अरुन्धती। विश्वजित् यज्ञमसौ कृतवान् रघु। विश्वजित् यज्ञमसौ कृतवान् रघु। प्रहस्तः केन हतः? लक्ष्मणेन हतः। रामायणस्य रचनाकारकः? रामायणस्य रचनाकार वाल्मीकि। कानि नृपदशरथपुत्र पुत्रवधूनामानि सन्ति? कानि नृपदशरथपुत्र पुत्रवधूनामानि सन्ति? रामस्य सीता, लक्ष्मणस्य उर्मिला, भरतस्य माण्डवी, शत्रुघ्नस्य श्रुतिकीर्ति आसन्। अतिकाय केन हतः? लक्ष्मणेन हतः। केन अस्त्रेण लक्ष्मण अतिकायम् अमारयत्? ब्रह्मास्त्रेण। कुम्भकर्ण कः अमारयत्? श्रीरामः। रावणं कः अमारयत्? श्रीरामः। मेघनाद केन हतः? लक्ष्मणेन। दारुकं कः अमारयत्? लक्ष्मणः। नरान्तक केन हतः? अंगदेन। देवान्तक केन हतः? हनुमता। अकम्पनं कः अमारयत्? सुग्रीवः। धन्यवाद। कानिचन प्रश्नानि आलोचना अकुर्वन्